सामुद्रिकमार्गान्वेषणात् परमेव आधुनिके काले विविधेभ्यः देशेभ्यः उद्घटितमभवत् प्रगतेः पृथक् पृथक् शताधिकदलद्वारम्। एतादृशमेव द्वारं सर्वथैव समीपस्थं भूयात् इत्याकांक्ष्य उन्नतप्रविधिप्रयोगपूर्वकं समुद्रेऽपि मानवनिर्मितः किं वा कृत्रिमः प्रणालः एव सृष्टङ्गतः ऊनविंशतिशताब्द्याः एकोनसप्ततितमे वर्षे। एषः आसीत् हिन्दमहासागरीय रक्तसागरतः आरभ्य अटलाण्टिकमहासागरीय भूमध्यसागरं यावत् सम्प्रसृतः 93,000,000 किलोमीटर मितलम्बात्मकश्च स्वेज् इत्याख्यः प्रणालविशेषः। स्वेज् केनाल् इत्येतेन नाम्ना प्रथितः स्वेज् प्रणालः अयं तदा फ्रान्स् ग्रेट् ब्रिटेन् देशाभ्यां प्रायः स्वलाभाधिक्यमेव अभिलष्य सृष्टः विकासितः अपि। परं साकल्येन समीक्षामहे चेत् स्वेजाख्यः सामुद्रिकः प्रणालः स्वसमारम्भवर्षम् आरभ्य अद्यापि समानभावेन हृत्स्पन्दनरूपं ख्यापयन् राजते वाणिज्यसंसारे। प्रारम्भे एकमार्गी अयं प्रणालः 15,000 तमाब्दे युगपद् इतः आगमनप्रत्यागमनसाधनार्थं 35,000 किलोमीटर मितेन समानान्तरजलमार्गेण अभवत् अन्वितः। इतः प्रतिदिनं 100,000 विशालभारवाहिजलपोतानाम् आगमनं निर्गमनं तु वैश्विकपरिप्रेक्ष्ये विशेषतस्तु एशिया यूरोप महाद्वीपीयदेशेभ्यः अतीव महत्वास्पदम्। अतैव स्वेज् प्रणालपरम् अधिकारमाधृत्य वारद्वयं ब्रिटेन द्वारा ख्यापितं समुद्घोषणम् अपाकृत्य भौगोलिकरूपेण अधिकाराधिक्यभाजः इजिप्ट देशस्य अधिकारे आयातः अयं स्वेज् प्रणालः 50,000+ स्वेज् केनाल् अथारिटी अर्थात् स्वेज् प्रणाल प्राधिकरणम् इत्येतस्य सञ्चालनेन सहैव। वस्तुतः तदैव आयातं प्रथमं स्वेज् प्रणालाधृतं कथञ्चित् आर्थिकं सङ्कटमपि। परं ततः आयातः कालः ऐषमः विगतसाप्ताहिकः यदा एवर् गिवेन् इत्येतन्नामकः रोटरडैम् जलपोताश्रयं प्राप्तुकामः अतिविशालभारवाहकः जलपोतः अत्र प्रणालारम्भे प्राविधिकवैफल्यकारणात् न केवलम् अवरुद्धः अपि तु अनेन जलपोतेन तु एतत् मार्गाधृतः समग्रः एव वाणिज्यपथव्यवहारः सप्ताहावधिं यावत् अवरोधितः। अस्मिन्नवधौ वाणिज्यजगतः तैलवातीन्धनादिनैकसमवायाः विश्वस्मिन् विश्वे विशेषतस्तु एशिया यूरोप महाद्वीपीयभूखण्डे अभवन् वाणिज्यापचयं भजमानाः। अन्ततः एवर्ग्रीन् इत्येतस्य समवायस्य एवर्गिवेन् इत्याख्यः जलपोतविशेषः अयं सामुद्रिकतरङ्गोपचयकारणात् अथ सहायकनौकाविशेषाणां साहाय्यम् अवाप्य स्थितिरोधं न्यकृत्य परिचालनाय सम्भूतः सज्जः। एवं साप्ताहिकः वाणिज्यावरोधः प्रत्यक्षतस्तु सम्प्रति समाप्तिं गतः। परं परोक्षतः अर्थतन्त्राश्रितः वाणिज्यैकधृतमानः अधुनातनसंसारः अग्रिमसप्ताहावधिं यावत् स्थितिं प्राक्तनसदृशीं भावयितुं संसिद्धः इव इति समाकल्यते। समग्रघटनाक्रमेण इदमेव सिद्धं यत् सततवाणिज्यवैभवार्जनक्रमे सामुद्रिकस्य व्यस्ततममार्गस्य स्वेजप्रणालस्य महत्ता शताधिकवर्षेभ्यः वृद्धिमेव सन्ततं स्पृशति इति। नारायणदत्तमिश्रविहितं वार्तावली वृत्तं डीडी न्यूज़।